श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं त्रिंशः सर्गः काल प्राप्त शारद चंद्र कुसुम कुमुदादि विभावैर उद्दीपीति पीना उद्दीपितानंगव्यतम रामं सीतां संस्मृत्य बहुशः शोचन्तं लक्ष्मणो वीरवाद पुरस्कारेण श्वासयति शरद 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 गुण संपद विभावैर भावित हृदयो रामः शरद संपतम स्तौति शरदागमे अपि अप्राप्त सुग्रीव उद्योगे प्रवर्तयितुं लक्ष्मणं च प्रेषयति गृहं प्रविष्टे सुग्रीवे विमुक्ते गगने गणैः वर्षरात्रे स्थितो रामः कामशोकाभिपीडितः पाण्डुरं गगनं दृष्ट्वा विमलं चन्द्रमण्डलं शारदीं रजनीं चैव दृष्ट्वा ज्योत्स्नानु लेपनां कामवृत्तं च सुग्रीवं नष्टां च जनकात्मजां दृष्ट्वा कालमतीपं च मुमोह परमातुरः सत्तु संज्ञाम् उपागम्य मुहूर्तान् मतिमान् नृपः मनस्तामपि वैदेहीं चिन्तयामास राघवः दृष्ट्वा च विमलं व्योम गता विद्युद्बलाहकं सारोवसं संगुष्टं विललापार्थया गिरा आसीनः पर्वतस्याग्रे हेमधातु विभूषिते शारदं गगनं दृष्ट्वा जगाम मनसा प्रियां सारसार वसं नादैः सारसारावनादिनी याश्रमे रमते बाला साध्य मे रमते कथं पुष्पितां चासनान् दृष्ट्वा काञ्चनानिव निर्मलाम् कथं सा रमते बाला पश्यन्ति माम पश्यति या पुरा कलहंसानां कलेन कलभाषिणी बुध्यते चारु सर्वांगी साध्य मे रमते कथं निस्वनं चक्रवाकानां निशम्य सहचारिणीं पुंडरीका विशालाक्षी कथमेषा भविष्यति सरांसि सरितो वापि काननानि वनानि च तां विना मृगशा वाक्षीं चरन्नाद्य सुखं लभे अपि तां यद्विद्वियोगाश्च सौखमार्याश्च भामिनीं सुदूरं पीडयेत् कामः शरद्गुण निरन्तरः एवमादि नरश्रेष्ठो विललाप नृपात्मजः विहङ्ग इव सारङ्गः सलिलं त्रिदशेश्वरात् ततश्च तत्सूर्य रम्येषु फलार्तीं गिरिसानुषु ददश पर्युपावृत्तो लक्ष्मीवान् लक्ष्मणोऽग्रजम् सविचिन्तया दुःसह सहया परीतं विसंज्ञमेकं विजते मनस्वी भ्रातुर्विषादात् वारितोति दीनः समीक्ष सौमित्रिरुवाच दीनं किमार्य कामस्य वशङ्गतेन किमात्मपौरुष्य पराभवेन अयं ह्रिया संह्रियते समाधिः किमत्र योगेन निवर्ततेन क्रियाभियोगं मनसप्रसादं समाधियोगानुगतं च कालं सहायसामर्थ्यमदीनसत्त्वः स्वकर्महेतुं च कुरुष्व तत् न जानकी मानववंशनाथ त्वया सनाता सुलभा परेण न चाग्निचूडां ज्वालितामुपेत्य न दह्यते वीरवरार्ह कश्चित् सलक्ष्मणं लक्ष्मणं प्रदृश्यं स्वभावजं वाक्यमुवाच रामः हितं च पत्यं च नयप्रसक्तं समामधर्मात् असमाहितं च निःसंशयं कार्यमवेक्षितव्यं क्रियाविशेषोऽप्यनुवर्तितव्यः न तु प्रवृद्धस्य दुरासदस्य कुमारवीर्यस्य फलं च चिन्तयम् अत पद्मापलाक्षाक्षीं मैथिलीमनुचिन्तयन् उवाच लक्ष्मणं रामो
मुखेव परिशुष्यता तर्पयित्वा सहस्राक्षः सलिलेन वसुन्धरां निर्वर्तयित्वा सस्यानि कृतकर्मा व्यवस्थितः दीर्घगम्भीरनिर्घोषाः शैलद्रुमपुरोगमाः विसृज्य सलिलं मेघाः परिशान्ता नृपात्मज नीलोत्पलदलश्यामाः श्यामामी कृत्वा दिशो दश विमदा इव मातङ्गाः शान्तवेगापयोधराः जलगर्भा महामेघाः कुटजार्जुन गान्धिनः चारित्वा विरता सौम्य वृष्टिवाता समुद्यताः घनानां वारणानां च मयूराणां च लक्ष्मण नादः प्रस्रवणानां च प्रशान्तः सहसा नघ अभिविरुष्टा महामेघे निमिलाश्चित्रमासानवः अनुलिप्ता इव भान्ति गिरयश्चन्द्ररश्मिभिः शाकासु सप्तच्छपादपादपानां प्रभासु तारार्कनिशाकराणां लीलासु चैवोत्तमवारणानां श्रियं विभज्याद्य शरत्प्रवृत्ता सम्प्रत्यनेकाश्रयचित्रशोभा लक्ष्मी शरत्काल गुणोपि गुणोपपन्ना सूर्याग्रहस्तप्रतिबोधितेषु पद्माकरेष्वभ्यधिकं विभाति सप्तच्छदानां कुसुमोपगन्धी षट्पादवृन्दैरनुगीयमानः मत्तद्विपानां पवनानुसारी दर्पे विनेष्यन् अधिकं विभाति अभ्यागतैश्चारु विशालपक्षैः स्मरप्रियैः पद्मराजोक्वकीर्णैः महानदीनां पुलिनोपयातैः क्रीडन्ति हंसा सह चक्रवाकैः प्रगल्पेषु च वारणेषु गवां समूहेषु च दर्पितेषु प्रसन्नतो यासु न निम्नगासु विभाति लक्ष्मीर्बहुधा विभक्ता नभः समीक्षाम्बुव वरैर्विमुक्तं विमुक्तबर्हा भरणावनेषु प्रिया स्वरक्ता विनिवृत्तशोभा गतोत्समा ध्यानपरा मयूराः मनोज्ञगन्धैः प्रियकैरनल्पैः पुष्पाग्रभारा वनताग्रशाकैः सुवर्णगौरैर्नयनाभिरामैरुद्योतिनातानीव वनान्तराणि प्रियान्वितानां नलिनीप्रियाणां वनप्रियाणां कुसुमोद्गतानां मदोत्कटानां मदलालसानां गजोत्तमानां गतयोद्यनमन्दाः व्यक्तं नभशस्त्रविदौ विगौतवर्णं कृशप्रवाहाणि नदीजलानि क्लह्लारशीताः पवना प्रवान्ति तमो विमुक्ताश्च दिशः प्रकाशाः सूर्यातपक्रामना नष्टक्रमणा नष्ट पङ्का भूमिश्चिरोद्दाटित मान्दरेणुः अन्योन्यवैरेण समायुतानाम् उद्योगकालोऽद्य नराधिपानां शरद्गुणाप्यपि क्षुरद्गुणायायितपुरूपशोभाः प्रहर्षिता पांसु समुत्थिताङ्गाः मदोत्कटा सम्प्रति युद्धलुब्धा वृषागवामद्यगता नदन्ती समन्मता तीव्रतरानुरागा कुलान्विता न मन्दगतिस्करेणुः मदान्वितं सम्परिवार्य यान्तं वनेषु भर्तारमनुप्रयाति त्यक्त्वा वरान्यात्मभि अविभूषितानि बर्हाणि तीरोपगता नदीनां निर्भत्स्यमाना इव सारसौघैः प्रयान्ति दीना विमना मयूराः
वित्रास्य कारण्डव चक्र वाकान् महारवै भिन्न कटागजेन्द्राः सरत्सु बुद्धाम्बुजभूषणेषु विक्षोभ्य विक्षोभ्य जलं पिबन्ति व्यपते पत पङ्कासु सवालुकासु प्रसन्नतोयासु सगोकुलासु ससारसारावविनादितासु नदीषु हंसा निपतन्ति हृष्टाः नदीगणप्रस्रवणो श्रवणोदकानाम् अतिप्रवृद्धानि निलज बर्हिणानां नदीघनप्रस्रवणोदकानाम् अतिप्रवृद्धानि लबर्हिणानां प्लवङ्गमानां च गतोत्सवानां ध्रुवं रवा सम्प्रति सम्प्रणष्टाः अनेकवर्णा सुविनष्टकाया नवोदिते तम्बुरद्धरेषु नष्टाः क्षुदार्दिता घोरविषा विलोप्य चिरोषिता विप्रसरन्ति सर्पाः चञ्चन्द्रकरस्पर्श हर्षोन्मीलित तारका अहो राघवती सन्ध्या जगातु स्वयमम्बरम् रात्रि शशाङ्कोदित सौम्य च वक्त्रा नारागणोन्मीलित चारुनेत्रा ज्योत्स्ना शुकं शुकप्रावरणाभि विभाति नारीव शुक्लां शुकसंवृताङ्गी विपक्वशाली प्रसवानि भुक्त्वा प्रहर्षिता सारस चारुपाङ्क्ति नभः समाक्रामति शीघ्रवेगा वातावधूता ग्रथितेव माला सुप्तैकसहंसं कुसुदैरुपेतं महाधृतस्थं सलिलं विभाति वनैर्विमुक्तं निशिपूर्णचन्द्रं तारागणाकीर्णमिवान्तरिक्षं प्रकीर्णहंसाकुलमेकलानां प्रबुद्धपद्मो पद्मोत्पलमालिनीनां वाप्युत् तमानामधिकाद्य लक्ष्मीर्वराङ्गनामिव भूषितानां वेणुस्वरव्यञ्जिततूर्यमिश्रः प्रत्यूपकाले निलसम्प्रवृद्धः सम्मूर्च्छितो गह्वर गोष् गोविष्टनशानाम् अन्योन्यमायुपूरयतीव शब्दः नवैर्नदीनां कुसुमप्रहासैः व्याधूयमानै मृदुमारुतेन दौतामलक्षौ मपटप्रकाशैः कूलानि कौशैरूपशोभितानि वनप्रचण्डा मधुपानशौण्डाः प्रियान्विता षट्चरणा प्रहृष्टाः वनेषु मत्ता पवनानुयात्रां कुर्वन्ति पद्मासनरेणुगोराः जलं प्रसन्नं कुसुमप्रहासं क्रौञ्चस्वनं शालिवनं विपक्वं मृदुश्च वायुविमलश्च चन्द्रः शंसन्ति वर्षव्ययनीतकालं मीनोपसन्दर्शितमेकलानां नदीवधूनां गतयोद्यमन्दाः कान्तोपभुक्ता लसगामिनीनां प्रभातकालो शिवकामिनीनां सचक्रवाकानि सशैवलानि कौशैर्दुकूलैरिव संवृतानि सपत्ररेखानि सरोचनानि वधूमुखानि नदीमुखानि
प्रफुल्लबाणासनचित्रितेषु प्रहृष्टषट्पादनिकूजितेषु गृहीतचापोद्यतदण्डचण्डः प्रचण्डचापोद्यवनेषु कामः लोकं सुवृष्ट्या परितोषयित्वा नदीस्तटाकानि च पूरयित्वा निष्पन्नसस्यां वसुधां च कृत्वा त्यक्त्वा नभस्तोयदरा प्रणष्टाः दर्शयन्ति शरन्नद्यः पुलिनानि शनैः शनैः नवसङ्गमसव्रीडा जगनानिवयोषितः प्रसन्नसलिला सौम्य कुरराभिविनादिताः चक्रवाकगणाकीर्णान् विभान्ति सलिलाशयाः अन्योन्यबद्धवैराणां जिगीषूणां नृपात्मज उद्योगसमय सौम्य पार्थिवानानुपमा उपास्थितः इयं सा प्रथमा यात्रा प्रतिवानां नृपात्मज पार्थिवानां नृपात्मज इयं सा प्रथमा यात्रा पार्थिवानां नृपात्मज न च पश्यामि सुग्रीवम् उद्योगं च तथाविधम् असना सप्तपर्णाश गोविदाराश्च पुष्पिताः दृश्यन्ते बन्धुजीवाश श्यामाश गिरिसानुषु हंससारसचक्राह्वैः कुररैश्च समन्ततः पुलीनान्य विवकीर्णानि नदीनां पश्य लक्ष्मण चत्वारो वार्षिका मासा गता वर्षशतोपमाः मम शोकापि तप्तस्य तथा सीतामपश्यतः चक्रवाकीव भर्तारं पृष्ठतोऽनुगतावनं विषमं दण्डकारण्यं मुद्यानमिव चाङ्गदाम् प्रियविहीने दुःखार्ते हृतराज्ये विवासिते कृपां न कुरुते राजा सुग्रीवो मयि लक्ष्मण अनाथो हृतराज्योऽहं रावणेन च दर्शितः दीनो दूर गृहः कामी मां चैव शरणं गतः इत्येतैः कारणैः सौम्य सुग्रीवस्य दुरात्मनः अहं वानरराज्यस्य राजस्य परिभूतः परन्तपः सकालं परिसङ्ख्याय सीतायाः परिमार्गणे कुतार्थः समयं कृत्वा दुर्मतिर्नावबुध्यते स किष्किन्धां प्रविश्य त्वं ब्रूहि वानरपुङ्गवं मूकं ग्राम्यसुखे सक्तं सुग्रीवं वचनां मम अर्थिनामुपमापन्नानां पूर्वं चाप्युपकारिणाम् आशां संश्रुत्य यो हन्ति सलोके पुरुषाधमः शुभं वा यदि वा पापं यो हि वाक्यमुदीरयम् मुदीरितं सत्येन परिगृह्णाति सवीरपुरुषोत्तमः कृतार्था ह्यकृतार्थानां मित्राणां न भवन्ति ये तानृतानपि क्रव्याताः कृतज्ञानोपभुञ्जते नूनं काञ्चन पृष्ठस्य विकृष्टस्य मयारणे द्रष्टुमिच्छसि चापस्य रूपं विद्युद्गणोपमं घोरं निर्घोषं क्रुद्धस्य मम संयुगे निर्घोषमिव वज्रस्य पुनः संश्रोतुमिच्छसि काममेवं गतोर् अप्यस्य परिज्ञातो पराक्रमे त्वत्सहायस्य मे वीर न चिन्ता स्यान्नृपात्मज यतर्थमयमारभ्य कृतः परपुरञ्जय सममं नाभिजानाति कृतार्थः प्लवगेश्वरः वर्षासमयकालं तु प्रतिज्ञाय हरीश्वरः व्यतीतां चतुरो मासान् विहरन्नावबुध्यते सामात्य परिषत्क्रीडन् पानमेवोपसेवते शोकदीनेषु नास्मासु सुग्रीवः कुरुते दयाम्
उच्यतां गच्छ सुग्रीवस्त्व त्वया वीर महाबल मम रोषस्य यद्रूपं ब्रूयात् ब्रूयाश्चैनामिदं वचः न स संकुचितपन्ता येन वालीहतो गतः समये तिष्ठ सुग्रीव मा वालिपतमन्वगाः एक एव रणे वाली शरेण निहतो मया त्वां तु सत्यादधिक्रान्तं हनिष्यामि स बान्धवं यदेवं विहिते कार्ये यद्दितं पुरुषशब तत्तद्ब्रूहि नरश्रेष्ठ स्वरकालव्यतिक्रमः कुरुष्व सत्यं मम वानरेश्वर प्रतिश्रुतं धर्ममवेक्ष्य शाश्वतं मा वालिनं प्रेतगतो यमक्षये त्वमद्य पश्ये पश्येर्मम शोधितशरैः सपूर्वजं तीव्र विवृद्धकोपम् लालप्यमानं प्रसमीक्ष्य दीनं चकार तीव्रां मतिमुग्रतेजा हरीश्वरे मानव वंशवर्धनः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे त्रिंशः सर्गः।